श्रीमाते नमः श्रीमाते नमः पद्ममालाधरायै नमः श्रीमाते नमः देव्यै नमः श्रीमाते नमः पद्मिन्यै नमः श्रीमाते पद्मगन्धिन्यै नमः श्रीमाते नमः पुण्यगन्धायै नमः श्रीमाते नमः सुप्रसन्नायै नमः श्रीमाते नमः प्रसादाभिमुखीयै नमः श्रीमाते नमः प्रभायै नमः श्रीमाते नमः चन्द्रवदनायै नमः श्रीमाते नमः चन्द्रायै नमः श्रीमाते नमः चन्द्रसहोदर्यै नमः श्रीमाते नमः पुत्र्यै नमः श्रीमाते नमः शिवायै नमः श्रीमाते नमः शिवकर्यै नमः श्रीमाते नमः नमः श्रीमाते नमः विमलायै नमः श्रीमाते नमः विश्वजनन्यै नमः श्रीमाते नमः दारिद्र्यनाशिन्यै नमः श्रीमाते नमः प्रीतिदुष्करिण्यै नमः श्रीमाते नमः शान्त्यै नमः श्रीमाते नमः शुक्लमालाम्बरायै नमः श्रीमाते नमः श्रियै नमः श्रीमाते नमः भास्कर्यै नमः श्रीमाते नमः बिल्वनिलयायै नमः श्रीमाते नमः ॐ वरारोहायै नमः श्रीमाते नमः ॐ यशस्विन्यै नमः श्रीमाते नमः ॐ वसुन्धरायै नमः श्रीमाते नमः राङ्गायै नमः श्रीमाते नमः हरिण्यै नमः श्रीमाते नमः हेममालिन्यै नमः श्रीमाते नमः धनधान्यकर्यै नमः श्रीमाते नमः सिद्ध्यै नमः श्रीमाते नमः सौम्यायै नमः श्रीमाते नमः शुभप्रदायै नमः श्रीमाते नमः नृपवेशगतानन्दायै नमः श्रीमाते नमः वरलक्ष्मी नमः श्रीमाते नमः सुप्रदायै नमः श्रीमाते नमः शिवायै नमः श्रीमाते नमः हिरण्यप्राकारायै नमः श्रीमाते नमः समुद्रतनयायै नमः श्रीमाते नमः शिवायै नमः श्रीमाते नमः मङ्गलादेव्यै नमः श्रीमाते नमः विष्णुवक्षस्थलस्थितायै नमः श्रीमाते नमः प्रसन्नाक्षै नमः श्रीमाते नमः नारायणसमाश्रितायै नमः श्रीमाते नमः दारिद्र्यध्वंसिन्यै नमः श्रीमाते नमः सर्वोपद्रववारिण्यै नमः श्रीमाते नमः नवदुर्गायै नमः श्रीमाते नमः महाकाल्यै नमः श्रीमाते ॐ नमः ब्रह्मविष्णुशिवात्मिकायै नमः श्रीमाते नमः कालज्ञानसम्पन्नायै नमः श्रीमाते नमः भुवनेश्वर्यै नमः श्रीमाते नमः శ్రీమాత్రే నమః శ్రీమాతే నమః ఈ యొక్క కుంకుమల్లో రెండు ఆ ప్లేట్లో వేయండి అమ్మవారికి వేయిస్తారు అందరు కలెక్ట్ చేసుకోండి మధ్య మధ్య
లేదు నందాన చెరువు కట్టండి